सनातन महाद्रुमा नम्मा हेमమేయ సనాతన సంస్కృతి యవాహిని ఋతి స్మృతి పురాణానాం ఆలయం కరుణాలయం నమామి భగవత్పాదశంకరం లోకశంకరం నమస్తస్మై భగవతే శంకరాచార్యరూపిణే येन वेदान्तविद्येयम् उद्धृता वेदसागरात् सौन्दर्यलहरीकर्त्रे सर्वमङ्गलदायिने शङ्कराचार्यवर्याय यतिराजाय नमः टिल्लेखा तन्वीं तपनशशि वैश्वानरमयीं निषण्णां षण्णामप्युपरि कमलां तव कलां महापद्माटव्यां मृदि कमलमायेन मनसा महान्तः पश्यन्तो दधति परमाह्लादलहरीम् यि वितरदृष्टिं स करुणाम् इति स्तोतुं वाञ्छन् कथयति भवानि त्वमिति यः तदैव तस्मै दिशसि निजसायुज्य पदवीं मुकुन्द ब्रह्मेन्द्रस्फुटमकुटनीराजितपदाम् त्वया हृत्वा वामं वपुरपरितृप्तेन वा मनसा शरीरार्धं शम्भोः अपरमपि शङ्के हृतमभूत् यदेतत्त्वद्रूपं सकलमरुनाभं त्रिनयनम् उचाभ्यामानम्रम् उटिलशिचूडालमकुटम् जगत्सूते धाता हरिरवति रुद्रः क्षपयते तिरस्कुर्वन्ेतत् स्वमपि वपुरीशस्तिरयति सदा पूर्वस् सर्वं तदिदमनुगृह्णाति च शिवः तवाज्ञामालम्ब्य क्षणचलितयोर्भ्रूलतिकयोः त्रयाणां देवानां त्रिगुणजनितानां तव शिवे भवेत् पूजा पूजा तव चरणयोर्या विरचिता तथा हि त्वत्पादोद्वहनमणिपीठस्य निकटे स्थिता ह्येते शश्वत मुकुलितकरोत्तं समकुटाः ्रजति हरिराप्नोति विरतिं विनाशं केनाशो भजति धनदो याति निधनम् वितन्द्री माहेन्द्रि विततिरपि सम्मिलितदृशा महासंहारेऽस्मिन् विहरति सति त्वत्पतिरसौ जपो जल्पशिल्पम् सकलमपि मुद्रा विरचना गतिप्रादक्षिण्यक्रमणमशनाद्याहुतिविधिः प्रणामः संवेशः सुखमखिलमात्मार्पणदृशा सपर्या पर्यायः तव भवतु यन्मे विलसितम् सुधामप्यास्वाद्य रिणीं विपद्यन्ते विश्वे विधिशतमखाद्यादिविशदः करालं यत्क्ष्वेलं कबलितवतः कालकलना न शम्भोस्तन्मूलं तव जननिताटङ्कमहिमा किरीटं वैरिञ्चं परिहरपुरः कैटभभिदः कठोरे कोटीरे स्खलसि जहिजम्भारिमकुटम् प्रणम्रेष्वेतेषु प्रसभमुपयातस्य भवनम् भवस्याभ्युत्थाने तव परिजनोक्तिर्विजयते स्वदेहोद्भूताभिः घृणिभिरणिमाद्याभिरभितो निषेव्ये नित्ये त्वा ಅಹಮಿತಿ ಸದಾ ಭಾವಯತಿ ಯಹ ಕಿಮಾಶ್ಚರ್ಯಂ ತಸ್ಯ ತ್ರಿನಯನ ಸಮೃದ್ಧಿಂ ತ್ರಿನಯತೋ ಮಹಾ ಸಂವರ್ತಾಗ್ನಿಃ ವಿರಚಯತಿ ನೀರಾಜನ ವಿಧಿಂ ಧನ್ಯವಾದಗಳು ಹೆಚ್ಚಿನ ವಿಡಿಯೋ ಅಪ್ಡೇಟ್ಗಳಿಗಾಗಿ ನಮ್ಮ ಚಾನೆಲ್ಗೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಆಗಿ